क्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। नमः शान्ताय दिव्याय सत्यधर्मस्वरूपिणे स्वानन्दामृततृप्ताय श्रीधराय नमो नमः। शङ्कारूपेण मच्चित्तं पङ्कीकृतमबोध्यय किङ्करीयस्य सामाया शङ्कराचार्यमाश्रये। प्रह्लादवरदो देवो यो नृसिंहः परो हरिः नृसिंहोपासकं नित्यं तं नृसिंहगुरुं भजे। श्रीसच्चिदानन्दशिवाभिनव्य नृसिंहभारत्यभिधान् यतीन्द्रान् विद्यानिधीन् मन्त्रनिधीन् सदात्मनिष्ठान् भजे मानवशम्भुरूपान्। सदात्मध्याननिरतं विषयेभ्यः पराङ्मुखं नौमि शास्त्रेषु निष्णातं चन्द्रशेखरभारतीं। विवेकिनं महाप्रज्ञं धैर्यौदार्यक्षमानिधिं सदाभिनवपूर्वं तं विद्यातीर्थं गुरुं भजे। अज्ञानां जाह्नवीतीर्थं विद्यातीर्थं विवेकिनां सर्वेषां सुखदं तीर्थं भारतीतीर्थमाश्रये। विद्याविनयसम्पन्नं वीतरागं विवेकिनं वन्दे वेदान्ततत्त्वज्ञं विधुशेखरभारतीं। पञ्चाशल्लिभिर्विभक्तमुखदोपन्मध्यवक्षस्थलां भास्वन्मौलिनिबद्धचन्द्रशकलां मापीन तुङ्गस्तनीं मुद्रामक्षगुणं सुधाढ्यकलशं विद्यां च हस्ताम्बुजैः बिभ्राणां विशदप्रभां त्रिनयनां वाग्देवतामाश्रये। शान्तं पद्मासनस्थं शशधरमकुटं पञ्चवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशुमभयदं दक्षभागे वहन्तं नागं पाशं च घण्टां प्रलयहुतवहं साङ्कुशं वामभागे नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि। आरोग्यं पद्मबन्धुर्वितरतु नितरां सम्पदं शीतरश्मिः भूलाभं भूमिपुत्रः सकलगुणयुतां वाग्विभूतिं च सौम्यः। सौभाग्यं देवमन्त्री रिपुभयशमनं भार्गवः शौर्यमार्किः दीर्घायुष्यं हि केयो विपुलतरयश केतुराचन्द्रतारम्। अरिष्टानि प्रणश्यन्तु दुरितानि भयानि च शान्तिरस्तु शुभं मेस्तु ग्रहा कुर्वन्तु मङ्गलम्। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। गुरुवातपुरनाथ कटाक्षपात्रं नारायणीयाख्य मध्वर्पितभृङ्गराजं श्रीमातृदत्ततनयं जगतां वरेण्यं नारायणं गुरुवरं प्रणमामि नित्यं। नारायणं गुरुवरं प्रणमामि नित्यं। कृष्णो रक्षतु मां चराचरगुरुः कृष्णं नमस्ते सदा। कृष्णेनैव सुरक्षितो असकृत् कृष्णाय दत्तं मनः। कृष्णादेव समुद्भव मम विभोः कृष्णस्य दासोऽस्म्यहम्। कृष्णे भक्ति अचञ्चलस्तो भगवान् हे कृष्ण तुभ्यं नमः। हे कृष्ण तुभ्यं नमः।
अनन्तसंसारसमुद्रतारा नौकायिताभ्याम् गुरुभक्तिदाभ्याम् वैराग्यसाम्राज्यदपूजनाभ्याम् नमो नमः श्री गुरुपादुकाभ्याम् नमो नमः श्री गुरुपादुकाभ्याम्। श्रीमन्नारायणीयम् प्रथमस्कन्धपरिच्छेदः श्रीभगवन्महिमानुवर्णनम्। सान्द्रानन्दावबोधात्मकमनुपमितम् कालदेशावधिभ्याम् निर्मुक्तम् नित्यमुक्तम् निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टम् दृष्टमात्रे पुनरुरुपुरुषार्थात्मकम् ब्रह्मतत्त्वम् तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्तभाग्यम् जनानाम् विश्वस्मै नमः। एवम् दुर्लभ्यवस्तुन्यपि सुलभतया हस्तलब्धे यदन्यत् तन्वा वाचा धिया वा भजति बत जनः क्षुद्रतैव स्फुटेयम्। एते तावद्वयम् तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनम् गुरुपवनपुराधीशमेवाश्रयामः। विष्णवे नमः। सत्त्वम् यत्तत्पराभ्यामपरिकलनतो निर्मलम् तेन तावद्भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशक्षूयते व्यासवाक्यम्। तत्स्वच्छत्वाद्यदच्चादितपरसुख चिद्गर्भनिर्भासरूपम् तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते वषट्काराय नमः। निष्कम्पे नित्यपूर्णे निरवधि परमानन्दपीयूषरूपे निर्लीनानेकमुक्तावलिसुभगतमे निर्मलब्रह्मसिन्धौ कल्लोलोल्लासतुल्यम् खलु विमलतरम् सत्त्वमाहुस्तदात्मा कस्मान्नो निष्कलस्त्वम् सकल इति वचस्त्वत्कलास्वे बभूमन्। भूतभव्यभवत्प्रभवे नमः। निर्व्यापारोऽपि निष्कारणमज भजसे यत्क्रियामीक्षणाख्याम् तेनैवोदेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले तस्या संशुद्धमंशम् कमपि तमतिरोधायकम् सत्त्वरूपम् सत्त्वम् धृत्वा दधासि स्वमहिमविभवाकुण्ठवैकुण्ठरूपम्। भूतकृते नमः। तत्ते प्रत्याग्रधाराधरललितकलायावली केलिकारम् लावण्यस्यैकसारम् सुकृतिजनदृशाम् पूर्णपुण्यावतारम् लक्ष्मीनिश्यङ्कलीलानिलयनममृतस्यन्द सन्दोहमन्तसिञ्चत्सञ्चिन्तकानाम् वपुरनुकलये मारुतागारनाथ। भूतभृते नमः। कष्टाते सृष्टिचेष्टा बहुतर भवखेदावः जीवभाजामित्येवम् पूर्वमालोचितमजितमया नैव मद्याभिजाने नो चेज्जीवा कथं वा मधुरतरमिदं त्वद्वपुश्चिद्रसार्द्रम् नेत्रैः श्रोत्रैश्च पीत्वा परमरससुधाम्भोधिपूरे रमेरन् भावाय नमः।
नम्राणां सन्निधत्ते सततमपि पुरस्तैरनभ्यर्थितानप्यर्थान् कामानजस्रं वितरति परमानन्दसान्द्रां गतिं च इत्थं निःशेषलभ्यो निरवधिकफल पारिजातो हरे त्वम् क्षुद्रं तं चक्रवाटीद्रुममभिलषति व्यर्थमर्त्युरजोऽयम् भूतात्मने नमः। कारुण्यात् काममन्यं ददति खलु परे स्वात्मदस्त्वं विशेषादैश्वर्यादीशतेऽन्ये जगति परजने स्वात्मनोऽपीश्वरस्त्वं त्वय्युच्चैरारमन्ति प्रतिपदमधुरे चेतनास्पीतभाग्यास्त्वं चात्मा राम एवेत्यतुलगुणगणाधार शौरे नमस्ते भूतभावनाय नमः। ऐश्वर्यं शङ्करादीश्वरविनियमनं विश्वतेजोहराणाम् तेजःसंहारि वीर्यं विमलमपि यशो निःस्पृहैश्चोपगीतम् अङ्गासङ्गा सदा श्रीरखिल विदसि न क्वापि ते सङ्गवार्ता तद्वातागारवासिन्मुरहर भगवच्चब्दमुख्याश्रयोऽसि भूतात्मने नमः इति प्रथमदशकं समाप्तम्। नारायण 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 नारायण।